श्रीं क्लीं ऐं बं बं हं सं तं पं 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 मं मं हं हं सं सं तं तं पं पं चं चं श्रीं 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 ह्रां ह्रां ह्रीं ह्रीं कामकाय नमो हृदय भगवते श्रीमते। ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जयि जयि तह तह पच पच पचय पचय। ॐ नमो अरं छं छुं श्रीं हुं सं चं वं रण रण सः क्षां क्षीं क्षुं क्षैं क्षैं श्रौं श्रौं शं शः श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रूं ह्रौं रं रः ह्रां ह्रीं द्रवे द्रवे नमो हृदये भगवते श्रीमते ठ ठ। अस्माकं श्रीरस्तु, प्रतिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शान्तिरस्तु, कान्तिरस्तु, कल्याणमस्तु, स्वाहा। एवमस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवद् अर्हत् सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शांति भट्टारक पाद पद्म प्रसाद सिद्धं शिवलयुरारोग्यैश्वर्य अभिवृद्धिरस्तु। सद्धर्म सशिष्य परिशिष्य प्रसिद्धन्तु नमः। ॐ रश्मदे श्री वर्तमान पर्यन्त चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परं मङ्गलं तेन अस्माकम् इहामुत्र च सिद्धिं तन्वन्तु सत्यं कार्येषु इहामुत्र च सिद्धिं पृच्छन्तु नः। ॐ नमो हृदय भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमन्नत्रयरूपाय दिव्यतेजोमूर्तये प्रभामण्डलमण्डिताय द्वादशकं सहिताय अनचतुष्टय सहिताय समक्षं केवलज्ञानलक्ष्मीशोभिताय अष्टादशदोषरहिताय शतध्वनि संयुक्ताय परमेष्टि पवित्राय सम्यक् स्वयं भुवे सिद्धाय बुधाय परमात्मने परम सुखाय त्रैलोक्यमहिताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शन वीर्य सुखासत्पदाय त्रैलोक्य वशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत्पणमण्डलमण्डिताय ऋषियारिका शावक प्रमुचित संभोग सर्वविनाशनाय ख्यातिकरम श्रेयंकराय अजराय अपवाय अस्माकं श्रेष्ठ श्रीमान रमेश जैन जी सहारनपुर निवासिनाचा परिवार एवं श्रेष्ठ श्रीमान अभिषेक जैन जी मवई निवासिनाचा परिवार एवं श्रेष्ठ श्रीमान गौरव जी रजनी जी एवं मेरू जैन जी के शीघ्र स्वास्थ्य लाभ हेतु सुनपुरा निवासिनाचा परिवार एवं श्रेष्ठ श्रीमान रविकांत जी सुनपुरा निवासिनाचा परिवार एवं श्रेष्ठ श्रीमान शुभम जी, मंजू जी, सविता जी, सुनीता जी, ममता जी, रिंकी जी, हिमांशु जी एवं अभयदानम संयुक्त परिवारस्य एवं श्रेष्ठ श्रीमान अशोक जैन जी एडवोकेट श्रीमती मीना जी अग्र निवासिनाचा परिवार एवं श्रेष्ठ श्रीमान प्रफुल्ल कुमार जैन जी, श्रीमती उषा जी, राजन जी इंदौर निवासिनाचा परिवार एवं राधे भैया जी की छोटी सुपुत्री शिवानी जी के शीघ्र स्वास्थ्य लाभ हेतु इंदिरापुरम निवासिनाचा परिवार। व्याधिं किरन्तु व्याधिं किरन्तु व्याधिं किरन्तु। श्री जिनाभिषेक पूजन प्रसादात् अस्माकं सेवकानां सर्वदोषोक्षोपविनाशनं भवतु। ॐ नमो हृदय भगवते प्रक्षिणाशेष दोषकल्मषाय देवते च मूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्नप्रणाशनाय सर्वरोगप्रकृतिविनाशनाय सर्वप्रकृतिपद्रविनाशनाय सर्वशान्तिकराय। ॐ राम ह्रीं ह्रूं वं नमः सः मम सर्वविघ्नं शान्तिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं पतिकामं बलिकामं क्रोधानन्दनं च सर्वराजानन्दनं सर्वग्राम नगर कीर्तिर्वट्मकल्पतन्वन्म सम्मानन्दनं सर्वानन्दनं कुरु कुरु स्वाहा। यत्सुखं त्रिश्लोकेषु याति सर्वयुचितम् अभ्यक्षेम आरोग्यं स्वस्तिरस्तु विधीयते शान्तिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलपौत्रनानि सदा सन्तु सद्धं शिवलयुरारोग्यैश्वर्य अभिवृद्धिरस्तु। ॐ ह्रीं श्रीं क्लीं ऐं नमः पर्यन्ताडं शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः पर्यन्ताडं शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं नमः पर्यन्ताडं शान्तिं कुरु कुरु स्वाहा। अन्यवल्लिविलासं सकलसुखललित्वात्मनल्पं धीरं वीरं शरीरं निरुपमणात्यच्च कीर्तिं सिद्धिं समृद्धिं पदददानि सुतं चर्पदापं कान्तिं शान्तिं समाधिं जगत्मत्तमा शान्तिधारा शान्तिधारा शान्तिधारा। सम्पूजिकानां प्रतिपालकानां यतेन्द्रसामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र।